राम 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 सर्वेभ्यः स्वागतम। वेलकम टू क्लास 81 of learning to chant Srimad Narayaniyam. गुरुरेव गतिर्गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरोः मतिरस्ति गुरौ मम पाहि गुरो श्रीकान्तो मातुलो यस्य जननी सर्वमङ्गला जनकः शङ्करो देवः तं वन्दे कुञ्जराननम् पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रम् राधा सहायमति सुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि. So we will start revision from Dashakam 45. Harshita. अयि सबल मुरारे पाणिजानुप्रचारैः किमपि भवन भागान् भूषयन्तौ भवन्तौ चलितचरणकञ्जौ मञ्जुमञ्जीरशिञ्जा श्रवणकुतुप्रभाजौ चेरतुश्चारुवेगात् मृदु मृदु विहसन्तावुन्निषद्दन्तवन्तौ वदनपतितकेशौ दृश्यपादाब्जदेशौ भुजगलितकरान्तप्यालगत्कङ्कणाङ्कौ मतिमहरतमुच्चैः पश्यतां विश्वनृणाम् अनुसरति जनौघे कौतुकव्याकुलाक्षे किमपि कृतनिनादं व्याहसन्तौ द्रवन्तौ वलितवदनपद्मं पृष्ठतो दत्तदृष्टी किनिवन विदधाथे कौतुकं वासुदेव द्रुतगतिषु पतन्ता उत्थितौ लिप्तपङ्कौ दिवि मुनिभिरपङ्कैः सस्मितं वन्द्यमानौ द्रुतमथ जननीभ्यां सानुकम्पं गृहीतौ मुहुरपि परिरब्धौ त्राग्युवाञ्चुम्बितौ च स्नुतकुचभरमङ्के धारयन्ती भवन्तं तरलमति यशोदास्तन्यदा धन्य धन्या कपटपशुपमध्ये मुग्धहासाङ्कुरन्ते दशनमुकुलहृत्यं वीक्ष्य वक्त्रञ्जहर्ष तदनुचरणचारी दारकैः साकमारात् निलयततिषुखेलन् बालचापल्यशाली भवनशुकविडालान् वत्सकांश्चानुधावन् कथमपि कृतहासैर्गोपकैर्वारितो भूः. Can't see the next one. हलधर सहितस्त्वयि यत्र यत्रोपयातः विवशपतितनेत्रास्तत्र तत्रैव गोप्यः विगलितगृहकृत्या विस्मृतापत्यभृत्याः मुरहर मुहुरत्यन्ताकुला नित्यमासन् प्रतिनवनवनीतं गोपिका दत्तमिच्छन् कलपदमुपगायन् कोमलं क्वापि नृत्यन् सदय युवतिलोकैरर्पितं सद्भिरश्नन् क्वचन नवविपक्वं दुग्धमप्यापि वस्त्वम् मम खलु बलिगेहे याचनं जातमास्ताम् इह पुनरबलानामक्रतो नैव कुर्वे इति विहितमतिः किन्देव सन्त्यज्य याज्ञां दधिघृतमहरस्त्वं चारुणाचोरणेन तव दधिघृतमोषे घोषयोषा जनानाम् अभजत हृदि रोषो नावकाशन्न शोकः हृदयमपि मुषित्वा
कृत्वा हर्षसिन्धौन्यथास्त्वं समम शमय रोगान् वातगेहाधिनाथ। इति श्रीमन्नारायणीये श्रीकृष्णस्य बालक्रीडावर्णनं नाम पञ्चचत्वारिंशत्तमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन् नमस्ते। अथ षट्चत्वारिंशत्तमं दशकम्। अयि देव पुरा किल त्वयि स्वयमुत्थानशये स्तनन्धये परिजृम्भणतोऽप्यपावृते वदने विश्वमजष्टवल्लवी। पुनरप्यथ बालकैः समं त्वयि लीला निरते जगत्पते फलसञ्चय वञ्चनक्रुधा तव मृद्भोजनमूचुरर्भकाः। I think that is still where we have completed. So we will begin from 46.3, and with regards to the two extra shlokas, I think at the end of 45th Dashakam, I went to the shloka. It was there in some other book also, and Kalkrishnan Mahodaya, others also sent me some pictures and this thing. So those two shlokas seem inserted. It is not Bhattatri's style, and also if you see the 45th Dashakam here, it ends with Vatageha Adhinatha Samamaya Shamaya Rogan, which is usually the last sentence where Bhattatri prays to Guru Ayyappan to eradicate all his ailments. So those two extra shlokas, again, the second shloka again ends with a similar line in eradication of ailments. But it is very unlikely to have two, if you have 10th verse like this and 12th verse like that again. So I don't think those two, that's why it is not there in SN Shastri also. So the shloka is nice, both of them are there. So we will not see them now, maybe at a later point of time, if need be, we will just learn those two shlokas for the sake. But it maybe is prakshipta, we call it some later addition, or somehow it has come into the grantha. So we will look at it later. So we will start at 46.3 now, Prithvi. Agite Pralayavadhau Vibho Kshiti Toyadi Samasta Bhakshinaha Mridupashanataha Ruja Bhavet Iti Bhita Janani Chukopasa Ayite Pralayavadhau Vibho Kshititoyadi Samasta Bhakshinaha Mridupashanataha Ruja Bhavet
रुजा भवेत् इति भीता इति भीता जननी चुकोपसा जननी चुकोपसा अयिते प्रलयावधौ विभो आयिते प्रलयावधौ विभो आयिते प्रलयावधौ विभो क्षितितो यादि समस्तभक्षिणः क्षितितो यादि समस्तभक्षिणः क्षितितो यादि समस्तभक्षिणः मृदुपाशनतो रुजा भवेत् मृदुपाशनतो रुजा भवेत् मृदुपाशनतो रुजा भवेत् इति भीता जननी चुकोपसा इति भीता जननी चुकोपसा इति भीता जननी चुकोपसा Full. अयिते प्रलयावधौ विभो क्षितितो यादि समस्तभक्षिणः मृदुपाशनतो रुजा भवेत् इति भीता जननी चुकोपसा अयिते प्रलयावधौ विभो क्षितितो यादि समस्तभक्षिणः मृदुपाशनतो रुजा भवेत् इति भीता जननी चुकोपसा Good. Rishita. अयि दुर्विनयात्मक त्वया त्वया किमु मृत्सा किमु मृत्सा बत वत्स बत वत्स भक्षिता भक्षिता इति मातृगिरम् इति मातृगिरम् Don't say matrugiram. That takara should not have dvitva. It says matru. Iti matrugiram. इति मातृगिरम् Chiram vibho. चिरं विभो Vitathan tvam. Vitathan tvam. वितथान् त्वं Pratijagnishe. प्रतिजग्निषे Hasan. हसन् Ayidurvinaya. अयि दुर्विनय Can't hear you now. Yeah. Anna, your voice is breaking. Ayidurvinaya. अयि दुर्विनय Atmakatvaya. आत्मकत्वया
किमुमृत्सा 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 बत वत्स भक्षिता बत वत्स भक्षिता बत वत्स भक्षिता इति मातृगिरम् इति मातृगिरम् चिरं विभो चिरं विभो वितथान्त्वं वितथान्त्वं प्रतिजज्ञिषे हसन् प्रतिजज्ञिषे हसन् अयि दुर्विनयात्मकत्वया अयि दुर्विनयात्मकत्वया किमुमृत्सा बत वत्स भक्षिता किमुमृत्सा बत वत्स भक्षिता किमुमृत्सा बत वत्स भक्षिता इति मातृगिरं चिरं विभो इति मातृगिरं चिरं विभो वितथान्त्वं प्रतिजज्ञिषे हसन् वितथान्त्वं प्रतिजज्ञिषे हसन् अयि दुर्विनयात्मकत्वया किमुमृत्सा बत वत्स भक्षिता इति मातृगिरं चिरं विभो वितथान्त्वं प्रतिजज्ञिषे हसन् गुड पृथ्वी अयिते सकलैः विनिश्चिते विमतिः चेद्वदनं विदार्यताम् इति मात्र विभर्त्सितः मुखं विकसत् पद्मनिभं व्यदारयः अयिते सकलैर्विनिश्चिते विमतिश्चेद्वदनं विदार्यताम् इति मात्र विभर्त्सितः मुखं विकसत् पद्मनिभं व्यदारयः अयिते सकलैर्विनिश्चिते
अयिते सकलैर्विनिश्चिते अयिते सकलैर्विनिश्चिते विमतिश्चेद्वदनं विदार्यताम् विमतिश्चेद्वदनं विदार्यताम् विमतिश्चेद्वदनं विदार्यताम् इति मातृविभर्त्सितो मुखम् इति मातृविभर्त्सितो मुखम् इति मातृविभर्त्सितो मुखम् विकसत्पद्मनिभं व्यदारयः विकसत्पद्मनिभं व्यदारयः विकसत्पद्मनिभं व्यदारयः अयिते सकलैर्विनिश्चिते विमतिश्चेद्वदनं विदार्यताम् इति मातृविभर्त्सितो मुखम् विकसत्पद्मनिभं व्यदारयः अयिते सकलैर्विनिश्चिते विमतिश्चेद्वदनं विदार्यताम् इति मातृविभर्त्सितो मुखम् विकसत्पद्मनिभं व्यदारयः. Good. Next, put shloka 6. Apimrit अपीमृत लभदर्शन लभदर्शन oh, no लभदर्शन लभदर्शन उत्सुकाम् उत्सुकाम् जननीं ताम् बहुतर्पयन् इव पृथिवीं निखिलां न केवलं भुवनानि अप्यखिलानि अदीदृशः अपीमृल्लवदर्शन उत्सुकाम् जननीं तां बहु तर्पयन्निव पृथिवीं निखिलां न केवलं भुवनान्यपि अखिलान्यदीदृशः अपीमृल्लवदर्शनोत्सुकाम् जननीं तां बहु तर्पयन्निव
जननीं तां बहुदर्पयन्निव जननीं तां बहुदर्पयन्निव पृथिवीं निखिलान्न केवलम् पृथिवीं निखिलान्न केवलम् पृथिवीं निखिलान्न केवलम् भुवनान्यप्यखिलान्यदीदृशः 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 अभिमृल्लभदर्शनोत्सुकां जननीं तां बहुदर्पयन्निव पृथिवीं निखिलान्न केवलं भुवनान्यप्यखिलान्यदीदृशः अभिमृल्लभदर्शनोत्सुकां जननीं तां बहुदर्पयन्निव पृथिवीं निखिलान्न केवलं भुवनान्यप्यखिलान्यदीदृशः 7 कुहचित् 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 वनं वनं वनम् अम्बुधिः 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 क्वचित् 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 क्वचिदभ्रं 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 कुहचित् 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 रसातलं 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 मनुजाः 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 दनुजाः तनुजाः तनुजाः क्वचित् सुराः क्वचित् सुराः क्वचित् सुराः ददृशे तदृशे तदृशे किन्न तदा किन्न तदा किन्न तदा त्वदानने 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 कुहचिद्वनं कुहचिद्वनं कुहचिद्वनम् अम्बुधिः क्वचित् अम्बुधिः क्वचित् अम्बुधिः क्वचित् क्वचिदभ्रं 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 कुहचिद्रसातलं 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 मनुजादनुजाः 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 क्वचित् सुराः क्वचित् सुराः क्वचित् सुराः ददृशे किन्न ददृशे किन्न ददृशे किन्न तदा त्वदानने तदा त्वदानने तदा त्वदानने कुहचिद्वनमम्बुधिः क्वचित् कुहचिद्वनमम्बुधिः क्वचित् कुहचिद्वनमम्बुधिः क्वचित् क्वचिदभ्रं कुहचिद्रसातलं क्वचिदभ्रं कुहचिद्रसातलं क्वचिदभ्रं कुहचिद्रसातलं मनुजादनुजाः क्वचित् सुराः मनुजादनुजाः क्वचित् सुराः मनुजादनुजाः क्वचित् सुराः ददृशे किन्न तदा त्वदानने ददृशे किन्न तदा त्वदानने
ददृशे किन्न तदा त्वदानने कुहचिद्वनमम्बुधिः क्वचिदभ्रं कुहचिद्रसातलम् मनुजादनुजाः क्वचित्सुराः ददृशे किन्न तदा त्वदानने कुहचिद्वनमम्बुधिः क्वचिदभ्रं कुहचिद्रसातलम् मनुजादनुजाः क्वचित्सुराः ददृशे किन्न तदा त्वदानने. Good. Next, Prithvi. Kalasha. कलश कलश Ambudhi. अम्बुधि अम्बुधि Shayinam punaha. शायिनं पुनः शायिनं पुनः Paravaikuntha. परवैकुण्ठ परवैकुण्ठ Padadhi. पदाधि पदाधि Vasinam. वासिनं वासिनं Svapurascha. स्वपुरश्च स्वपुरश्च Nijarbhaka. निजार्भक निजार्भक Atmakam. आत्मकम् आत्मकम् Katidhatvam. कतिधात्वां कतिधात्वां न ददर्श. न ददर्श न ददर्श सामुखे. सामुखे सामुखे कलशाम्बुधि. कलशाम्बुधि कलशाम्बुधि शायिनं पुनः. शायिनं पुनः शायिनं पुनः परवैकुण्ठ. परवैकुण्ठ परवैकुण्ठ पदाधिवासिनम्. पदाधिवासिनं पदाधिवासिनं स्वपुरश्च. स्वपुरश्च स्वपुरश्च निजार्भकात्मकम्. निजार्भकात्मकं निजार्भकात्मकं कतिधात्वान्न. कतिधात्वान्न कतिधात्वान्न ददर्श सामुखे. ददर्श सामुखे ददर्श सामुखे कलशाम्बुधिशायिनं पुनः. कलशाम्बुधिशायिनं पुनः कलशाम्बुधिशायिनं पुनः परवैकुण्ठपदाधिवासिनम्. परवैकुण्ठपदाधिवासिनं परवैकुण्ठपदाधिवासिनं स्वपुरश्च निजार्भकात्मकम्. स्वपुरश्च निजार्भकात्मकं स्वपुरश्च निजार्भकात्मकम् last Am I frozen? Was my voice lagging? Okay, third line will repeat. Svapurascha nijaarbhakatmakam. स्वपुरश्च निजार्भकात्मकं स्वपुरश्च निजार्भकात्मकम् कतिधात्वान्न ददर्श सामुखे.
कतिधा त्वान्न ददर्श सामुखे कतिधा त्वान्न ददर्श सामुखे कलशाम्बुधिशायिनं पुनः परवैकुण्ठपदाधिवासिनं स्वपुरश्च निजार्भकात्मकं कतिधा त्वान्न ददर्श सामुखे कलशाम्बुधिशायिनं पुनः परवैकुण्ठपदाधिवासिनं स्वपुरश्च निजार्भकात्मकं कतिधा त्वान्न ददर्श सामुखे. Good. Next shloka. Spurti. Vikasat. You are muted. The video is on. विकसत विकसत Bhuvane. भुवने भुवने Mukhodare. मुखोदरे मुखोदरे Nanu bhuyaha. ननु भूयः ननु भूयः Api. अपि अपि Tatha vidhananaha. तथा विधाननः तथा विधाननः Anaya. अनया अनया Phutam. स्फुटं स्फुटं Ikshitaha. ईक्षितः ईक्षितः Bhavan. भवान् भवान् Anavastham. अनवस्थाम् अनवस्थाम् Jagatam. जगतां जगताम् Batatanot. वदातनोत् वदातनोत् Vikasat bhuvane. विकसत् भुवने विकसत् भुवने Mukhodare. मुखोदरे मुखोदरे Nanu bhuyopi. ननु भूयोऽपि ननु भूयोऽपि Tatha vidhananaha. तथा विधाननः तथा विधाननः Anaya sphutam. अनया स्फुटं Ikshito bhavan. ईक्षितो भवान् Anavasthan jagatam. अनवस्थां जगताम् Batatanot. वदातनोत् Vikasat bhuvane mukhodare. विकसत् भुवने मुखोदरे Nanu bhuyopi tatha vidhananaha. ननु भूयोऽपि तथा विधाननः Anaya sphutamikshito bhavan. अनया स्फुटमीक्षितो भवान् Anavasthan jagatam batatanot. अनवस्थां जगतां वदातनोत् विकसत् भुवने मुखोदरे ननु भूयोऽपि तथा विधाननः
अनया स्फुटमीक्षितो भवान् अनवस्थां जगतां वदातनोत् विकसद्भुवने मुखोदरे ननु भूयोऽपि तथा विधाननः अनया स्फुटमीक्षितो भवान् अनवस्थां जगतां वदातनोत्. Good. Next, Trishita. Dhritatatva. धृततत्त्व धृततत्त्व Dhiyam. भियं भियं Tadakshanam. तदाक्षणं तदाक्षणं Jananintam. जननीन्तां जननीन्तां Pranayena. प्रणयेन प्रणयेन Mohayan. मोहयन् मोहयन् Stanamamba. स्तनमम्ब स्तनमम्ब Disheti. दिशेति दिशेति Upasrijan. I think it is Upasrijan only. I don't think it is Upasajan. Or Upasajan. Okay, Upasajan. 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 उपासजन् उपासजन् Bhagavan. भगवन् भगवन् Adbhutabala. अद्भुतबाल अद्भुतबाल Pahi mam. पाहि मां पाहि मां Dhritatattvadhiyam. धृततत्त्वधियं धृततत्त्वधियं Tadakshanam. तदाक्षणं तदाक्षणं Jananintam. जननीन्तां जननीन्तां Pranayena mohayan. प्रणयेन मोहयन् प्रणयेन मोहयन् Stanamamba. स्तनमम्ब स्तनमम्ब Dishetyupasajan. दिशेत्युपासजन् दिशेत्युपासजन् Bhagavannadbhutabala. भगवन्नद्भुतबाल भगवन्नद्भुतबाल Pahi mam. पाहि मां पाहि मां Dhritatattvadhiyam tadakshanam. धृततत्त्वधियं तदाक्षणं धृततत्त्वधियं तदाक्षणं Jananintam pranayena mohayan. जननीन्तां प्रणयेन मोहयन् जननीन्तां प्रणयेन मोहयन् Stanamamba dishetyupasajan. स्तनमम्ब दिशेत्युपासजन् स्तनमम्ब दिशेत्युपासजन् Bhagavannadbhutabala pahi mam. भगवन्नद्भुतबाल पाहि मां भगवन्नद्भुतबाल पाहि मां धृततत्त्वधियं तदाक्षणं जननीन्तां प्रणयेन मोहयन् स्तनमम्ब दिशेत्युपासजन् भगवन्नद्भुतबाल पाहि मां धृततत्त्वधियं तदाक्षणं जननीन्तां प्रणयेन मोहयन् स्तनमम्ब दिशेत्युपासजन् भगवन्नद्भुतबाल पाहि माम् Iti Shriman Narayaniye
इति श्रीमन्नारायणीये इति श्रीमन्नारायणीये विश्वरूपदर्शनं नाम विश्वरूपदर्शनं नाम षट्चत्वारिंशत्तमं दशकं समाप्तम् इति श्रीमन्नारायणीये विश्वरूपदर्शनं नाम षट्चत्वारिंशत्तमं दशकं समाप्तम् नारायणाखिल गुरो भगवन् नमस्ते. Good. Next dashakam is Ulukha Bandhanam, 47th dashakam. Chandas is Rathodhata. I think we have seen this in the 4th dashakam. Kalyatam mama kurushvatavatim. Nice, it goes like the Ratha, that's why it's called Rathodhata. So this first shloka. Ekada dadhi vimatha karinim mataram samupasedivan bhavan stanya lolupataya nivarayan ankametya papivan payodharo ekada dadhi vimathakarinim mataram samupasedivan bhavan stanya lolupataya nivarayan ankametya papivan payodharo ekada dadhi vimathakarinim mataram samupasedivan bhavan
स्तन्यलोलुपतया निवारयन् स्तन्यलोलुपतया निवारयन् स्तन्यलोलुपतया निवारयन् अङ्कमेत्यपपिवान् पयोधरो अङ्कमेत्यपपिवान् पयोधरौ अङ्कमेत्यपपिवान् पयोधरौ एकदा दधिविमाथकारिणीम् एकदा दधिविमाथकारिणीं मातरं समुपसेविवान् भवान् स्तन्यलोलुपतया निवारयन् अङ्कमेत्यपपिवान् पयोधरौ एकदा दधिविमाथकारिणीं मातरं समुपसेविवान् भवान् स्तन्यलोलुपतया निवारयन् अङ्कमेत्यपपिवान् पयोधरौ Shloka 2, this will be a last shloka today. Ardhapita अर्धपीत अर्धपीत Kucha Kudmale कुचकुड्मले कुचकुड्मले Tvayi त्वयि त्वयि Snigdhahasa स्निग्धहास स्निग्धहास Madhura मधुर मधुर Ananambuje आननाम्बुजे आननाम्बुजे Dugdhamisha दुग्धमीश दुग्धमीश Dahane दहने दहने Parisrutam परिसृतं परिसृतं Dhattumasho धर्तुमाशो धर्तुमाशो Janani जननी जननी Jagamate जगामते जगामते Ardhapita अर्धपीत अर्धपीत Kuchakudmale कुचकुड्मले कुचकुड्मले Tvayi Snigdhahasa त्वयि स्निग्धहास Tvayi Snigdhahasa त्वयि स्निग्धहास त्वयि स्निग्धहास Madhurananambuje मधुराननाम्बुजे मधुराननाम्बुजे Dugdhamisha दुग्धमीश दुग्धमीश Dahane Parisrutam दहने परिसृतं दहने परिसृतं Dhartumasho धर्तुमाशो धर्तुमाशो Janani Jagamate जननी जगामते जननी जगामते Ardhapita Kuchakudmale Tvayi अर्धपीत कुचकुड्मले त्वयि अर्धपीत कुचकुड्मले त्वयि Snigdhahasa Madhurananambuje स्निग्धहास मधुराननाम्बुजे स्निग्धहास मधुराननाम्बुजे Ardhapita Kuchakudmale Tvayi Snigdhahasa Madhurananambuje अर्धपीत कुचकुड्मले त्वयि स्निग्धहास मधुराननाम्बुजे अर्धपीत कुचकुड्मले त्वयि स्निग्धहास मधुराननाम्बुजे
दुग्धमीश दहने परिसृतम् दुग्धमीश दहने परिसृतम् दुग्धमीश दहने परिसृतम् धर्तुमाशु जननी जगामते धर्तुमाशु जननी जगामते धर्तुमाशु जननी जगामते अर्धपीतकुचकुट्मले त्वयि स्निग्धहास मधुराननाम्बुजे त्वयि स्निग्ध अर्धपीत अर्धपीतकुचकुड्मले त्वयि स्निग्धहास मधुराननाम्बुजे दुग्धमीश दहने परिसृतम् धर्तुमाशु जननी जगामते. Good. That is for today. I will repeat the whole of Dashakam 46 and then these two shlokas of 47. Then we can have some questions if any of you have any doubts. Happy Vijayadashmi to everyone. Hope everyone revised some part of it yesterday, some part of Narayaniyam yesterday and recited in front of Bhagavan. Memorization tests for the next part, I think I will announce this week. Any other doubts, if it is there, I will, you can ask the questions later after I finish this recitation. अथ षट्चत्वारिंशत्तमं दशकम् अयि देव पुरा किल त्वयि स्वयमुत्थानशयेस्तनन्धये परिजृम्भणतोऽप्यपावृते वदने विश्वमचष्टवल्लभी पुनरप्यथ बालकैः समम् त्वयि लीला निरते जगत्पते फलसञ्चय वञ्चन क्रुधा तव मृद्भोजनमोचुरर्भकाः अयि ते प्रलयावधौ विभो क्षितितो यादि समस्तभक्षिणः मृदुपाशनतो रुजा भवेत् इति भीता जननी चुकोपसा अयि दुर्विनयात्मकत्वया किमु मृत्सा बत वत्स भक्षिता इति मातृगिरञ्चिरं विभो वितथान् त्वं प्रतिजज्ञिषे हसन् अयि ते सकलैर्विनिश्चिते विमतिश्चेद्वदनं विदार्यताम् इति मातृविभत्सितो मुखं विकसत्पद्मनिभं व्यदारयः अपि मृल्लभदर्शनोत्सुकां जननीं तां बहुतर्पयन्निव पृथिवीन्निखिलान्न केवलं भुवनान्यप्यखिलान्यदीदृशः कुहचिद्वनमम्बुधिः क्वचित् क्वचिदभ्रं कुहचिद्रसातलं मनुजादनुजाः क्वचित् सुराः ददृशे किन्न तदा त्वदानने कलशाम्बुधिशायिनं पुनः परवैकुण्ठपदाधिवासिनं स्वपुरश्च निजार्भकात्मकं कतिधा त्वान्न ददर्श सामुखे विकसद्भुवने मुखोदरे ननु भूयोऽपि तथा विधाननः अनया स्फुटमीक्षितो भवान् अनवस्थां जगतां बतातनोत् धृततत्त्वधियं तदा क्षणं जननीं तां प्रणयेन मोहयन् स्तनमम्बदिशेत्युपासजन् भगवन्नद्भुतबाल पाहि माम् इति श्रीमन्नारायणीये विश्वरूपदर्शनं नाम
षट्चत्वारिंशत्तमं दशकं समाप्तं नारायणाखिल गुरो भगवन् नमस्ते सप्तचत्वारिंशत्तमम् एकदा दधिविबाधकारिणीं मातरं समुपसेदिवान् भवान् स्तन्यलोलुपतया निवारयन् अङ्कमेत्यपिबान् पयोधरो अर्धपीतकुचकुड्मले त्वयि स्निग्धहासमधुराननाम्बुजे दुग्धमीशदहने परिसृतं धर्तुमाशु जननी जगामते. So that is that. Any questions regarding any pronunciation or any technical questions? You can raise your hands. Okay, if there's no question, it's very good. Update the script. Isn't it updated till 46 or 48 or something? Okay, if it is not, I will look into it. I will ask the volunteer to update. No problem. I will update the script on the course page. S. Ardhanari and then Shobha. Yes, Ardhanari, you can unmute yourself and speak. What is his Dashakam? Chandas name? There Chandas was Viyogini, if I'm not wrong. I had given it in the first slide of 46. Viyogini. Viyogini. Dhanyavadaha Mahodaya. Shobha. Yeah, Ram Ram. Ram. Can you tell me which that any other languages, which book you will suggest to buy? For other languages, see the script on the website I have updated in 4 different languages. Which language do you want? Yeah, Telugu. Telugu script is there on the course page, so you can probably download that and take a printout. That is a good idea. If not, Gita Press or Giri publications, they all have. I do not know exact publication, but they all have in multiple languages. So you can just any book will do fine. Most of the books have very same script. They are very small Pathabedas. So when I have one book, but it is so many corrections I have to do. So that's why. It is printing mistake in some publication that is there. A lot of mistakes. So that's why we do a standard publication, maybe something like Giri. Giri also, some of the books they have many editions. So some they have a lot of mistakes. Gita Press, if they have Narayaniyam, then mostly they are without mistakes. So they might have Pathabhedas. Okay. Thank you so much. Kali Krishnan Mahodaya. Gita Press. Giri. Krishnan Mahodaya. Kali Krishnan sir. Yes, can you hear me now? I can. Okay. Good morning to you, all of you. I just want to say thank you to each and every member of your team that is putting in infinite amount of effort, time, and dedication. And also my thanks and my gratitude to all the members who are participating. There is so many of them. And I hope that some of them can afford to donate some money for the infrastructure, for the continuation of these programs, for the foreseeable future or way beyond that. Again, thank you very much for all your great work. Thank you very much. Kali Krishnan Mahodaya is one of our strengths, one of our pillars. He is a great supporter of Vyoma. Words are not enough to describe his support, and his more than that, his encouragement for all the projects. Jyoti Shanai. And then that that Telugu book, the previous person who asked, they say Ramakrishna Math publication. I forgot to mention. They also have very good publications. So Ramakrishna Math, it is available in Telugu. You can use it. And Jyoti Shanai. Yeah. Good morning, Ram Guruji. Yeah. Happy Vijayadashmi belated. It's the first class that I missed on the last Saturday because I had to attend the Chandi Homam. But today when you started the 47,
I don't know why, but I'm finding the tune almost the same when reciting the 46th and 47. Am I missing something? Tunes can be same, as I said. It is very similar. Yeah. Is Ayideva Pura Kilatvayi, and 47 is I think it goes as Ekada Dadhivimathakarinim, because both have 11 letters in the second line, so it goes very similarly. But the first one has 10 letters in the first and third lines. So it is okay. Similar, it remains similar. Yeah, it's somewhat close by. Okay. But I just wanted to confirm because I thought maybe I lost the grasp having missed one class. So, what my thinking is correct that it's somewhat similar, right? Somewhat similar, yes. Okay. Okay. Thanks, Guruji. Thank you very much. Venkateshwaran. Namaskaram. 41 Dashakam, third the shloka, the Kimeshaha, you are introducing a Visarga. Will it not disturb that counting of the letters? Shaha. You see, in my book it is Kimesha, it is given. 41-3. Kimesha. See, what happens is that is in the third line end, Kimesha comes. So that is Shanka, Madha. It is middle. Huh? No. In the third shloka, it is the end of the second third line. pada. And then there is the fourth third pada. pada, right. If you see it as two lines, then it is in the middle. But if you see it as padas, it is in the third pada end. Shanka, Madha, Garavah, Kimeshaha. What happens is, in most of the books, every two padas are printed together with sandhis are formed. So the first and third pada, if there is some sandhi in the end, that sandhi happens. So what happens here is Kimeshaha. If we split, if we join, there is a Visarga Lopa and it becomes Kimesha Kin Chandanavo Gaulavo Taveti. So that Visarga Lopa happens because of sandhi. So since we are stopping at the end of third pada, you have to give the Visarga. There is no Chandobanga. Chandas does not go away. Chandas stay, no problem for the Chandas. Okay. So when we stop, we have to say Kimeshaha. Okay. Thank you. If you put the word by word somewhere, wherever it is, Kimeshaha will be given. Kimeshaha. Panchanatham Mahodaya. Swaminathan Mahodaya. Question along the same line. It's more on a doctrinal question. He asked a question, should we include the Visarga in the counting of letters? Because Visarga has no standing by itself, right? Lopa. So, should that be included in counting our letters? That's more of a... Visarga just makes it Guru. That is, if you know Chandas, Laghu and Guru, it makes it Dirgha, that is Guru Akshara, nothing else. That's it. Shubham Bhoyat Sarvebhyah Ram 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 Shubharatrihi Agrima Saptahante Shanivasare Drakshyamah. We will see you on next Saturday again, same time. Shubham Bhoyat Ram. Narayana Khila Guru Bhagavan Namaste.